महागणाधिपति देवताभ्यो नमामि नमः। प्रातःकाल अर्चनांच ध्यायामि, ध्यानं समर्पयामि, आवाहयामि, आवाहनं समर्पयामि। ओम शुक्लांबरधरं विष्णु शशिवर्णं चतुर्भुजं प्रसन्नवदनं ध्याये सर्वविघ्नोपशान्तये। सुमुखै च एकदन्त कपिलो गजकर्णकलम्बोदरस्य विकटो विघ्नराजो गणाधिप धूमकेतुर्गणाध्यक्षो बालचन्द्रो गजानना वक्रतुण्ड हेरम्बो शूर्पकर्णो स्कन्दपौर्वज षोडशैतानि नामानि विद्यारम्भे विवाच्य निर्गमेव तदा जना सङ्ग्रामेषु सर्वकार्येषु विघ्नः न जायते। ध्यायामि, ध्यानं समर्पयामि, पादयो पाद्यं समर्पयामि, हस्तयो अक्षिं मुखे आचमनं समर्पयामि। शुद्धोदकस्नानम् आपोष्टामयो भवामहेरणाय चक्षुष शुद्धोदकस्नानं समर्पयामि। ओम श्री सिद्धिबुद्धि समेत महागणाधिपति देवताभ्यो नमामि नमः। श्रीगन्धलेपनं समर्पयामि, धूपं दर्शयामि, दीपं दर्शयामि, धूपदीपानन्तरं यावच्छक्ति पूजां समर्पयामि। తొండమును ఏకదంతమంతో ఓరపుపజ్జయన్ వామహస్తమున్ మెండుగంలోహి గజ్జలమెల్ల నిజోపల మందహాసమున కొండనొక గుజ్జు రూపమున కోరిన విద్యలనెల్లను జయ్యుండి పార్వతీ తనయ గణాకేతిపైన గణాధ్యక్షాయ నమో బాలచంద్రాయ నమో గజాననాయ నమో ఓ వక్రతుండాయ నమః మేరంబాయ నమః స్కందపౌర్వజాయ నమః సర్వసిద్ధిప్రదాయకాయ నమామి నమః। यावच्छक्ति प्रातःकाल अष्टोत्तर नानाविध परिमलपत्र पुष्प पूजा समर्पयामि। ओं गणेशाय पादं पूजयामि, एकदन्ताय गुलपं पूजयामि, स्वल्पकर्णाय जान्नीं पूजयामि, विघ्नराजाय जंजयं पूजयामि, आमुहाय ऊरुं पूजयामि, एरम्बाय कटिं पूजयामि, लंबोदराय वदरं पूजयामि, गणनाथाय नाभिं पूजयामि, ओं वक्रतुण्डाय दन्तान् पूजयामि। सर्वमंगलमांगल्ये शिवे सर्वार्थसाधके शरण्ये त्र्यंबके देवी नारायणि नमोस्तुते। श्री महागणाधिपति देवताभ्यो नमामि नमः। प्रातःकाल यावच्छक्ति पूजां समर्पयामि, अवसर नैवेद्यं गुडशेखल निवेदनं समर्पयामि, ताम्बूलं समर्पयामि, भोगी फलैषकर्पूरै नागवल्लीदलचितं मुक्ताचूर्णसमायुक्तं ताम्बूलं समर्पयामि। ताम्बूलचर्वणानन्तरं शुद्ध आचमनं समर्पयामि। जय बोल जान्नीं पूजयामि, पीताम्बरधरे नमः, गुरुं पूजयामि, ललिताय नमः, बुधध्वजं पूजयामि, कंबुकण्ठाय नमः, खण्डं पूजयामि, पूर्णचन्द्राय नमः, सूर्यचंद्राग्निनेत्राय नेत्रं पूजयामि। ओम ऐं ह्रीं महाकाली महालक्ष्मी महादुर्गा महासरस्वती स्वरूपिणी नमः। श्री नागलक्ष्मी देव्ये नमामि नमः। प्रातःकाल यावच्छक्ति पूजां च सर्वमंगलमांगल्ये शिवे सर्वार्थसाधके शरण्ये त्र्यंबके देवी नारायणि नमोस्तुते। दीपलक्ष्मी देवताभ्यो नमामि नमः। साध्यं त्रिवत्य संयुक्तं वहिना योजितं गृहेण मंगलदीपं त्रैलोक्य तिमिरापहं नागलक्ष्मी देवी नमः। दीपं दर्शयामि। इदकाल